लक्ष्मीं जात वेदो ममावह तामाजात वेदो लक्ष्मीर्मनवगामिनीः यस्यामिरण्डं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वामृतमध्यामस्तिनाः दप्रबोधिनीं श्रियं देवीमवह्वगे श्रीर्मा देवी जुषतां तां सोऽस्मितामिरण्यप्राकारमार्ध्वां जलं तें तृप्तां तर्पयन्तीं पद्मेशितां पद्मवर्णां त्वामि भूपह्वगे श्रियं चन्द्रां प्रभासामिषसाद्भलन्तीं श्रियं लोके देवदुष्टामुदारां त्वां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसो दिजातो वनस्पतिस्तवृक्षोतबिल्वः तस्य फलाहानि तपसा निदन्तु माज्ञान्तरायाश्च बाह्याः लक्ष्मीः उपैतु मां देवसखा कीर्तिष्ठमणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुप्तिपाशामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णदमे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टान् करीषिणेः ईश्वरीकुं सर्वभूतानां त्वामि भोपह्वगे श्रियं मनसत्काममाभूः दिम्माच सत्यमशीमहि पशूनां रूपमन्नस्यामि श्रीशयतां यतः कर्धमेन प्रजाभूता मयि सम्भव गर्भव श्रियं मासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चक्लीरवसमेग्रहे निशदेवीं मातरं श्रियं मासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामृण्मयीं लक्ष्मीं जातवेदो ममावह तामावह जातवेदो लक्ष्मीर्मनवगामिनीः यस्यामिरण्यं प्रभूतं गावोदास्तुष्वाहं विन्देयं पुरुषारहं यश्रुतिप्रयतो भूत्वा जिहुयादाहज्वन्वहं श्रियं पञ्चदशं च श्रीरां सततं जपे पद्मिनि पद्मप्रिये पद्महस्ते पद्मालये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मतिसन्निधत्व पुत्रपौत्रधनं धान्यमस्तश्वाहा दिगवैरतं प्रजानां भवसि माता आयुष्मन्तं करोतु मां धनमग्निर्धनं आयुर्धनं सूर्योधनं वसुः धनमिन्द्रं धनमश्नुतेः वैपुत्रः सोमं मह्यं ददातु सोमिनीः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्तकृतपुण्यानां भक्तानाहं श्रीसूक्तं जपेस्ततः कालेषु वर्षन्तु ते विभावरिवो ब्रस्स विवृतः रोहन्तु सर्वबीजान्यवा ब्रह्मद्विषोदशि या सा पद्मासनस्ताबलगटितटी पद्मपत्रायताक्षि गम्भीरावर्धननाभिस्तनभरनमिदा शुभ्रवस्त्रोत्तरीयाः लक्ष्मीर्दिव्ये गजेन्द्रै मणिकणिकचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मोसगृहे सर्वमाङ्गल्ययुक्तां लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपां पुरां श्रीमन्मन्दकटाक्षलब्धविभवा ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिता